माना जाता है भगवान शिव ऊर्जा के स्रोत हैं और उन्हें बनाने, बचाने, नष्ट करने और बदलने वाले सर्वोच्च हैं। उन्हें आदि योगी या मूल योगी और नटराज या दिव्य नर्तक भी माना जाता है। ये मंत्र है शिव जी की ध्यान स्तुति, जो कि शिव जी को प्रसन्न करने हेतु गाई जाती है। इसे ध्यान से सुनें और मन लगाकर शिव जी का ध्यान करें। ध्याये नित्यं महेशं रजतगिरिनिभिं चारुचन्द्रं वतंसं रत्नाकल्पोज्ज्वलां परशुमृगवराभीतिहस्तं प्रसन्नं पद्मसीनं समं तातं स्तुततं अगर्ण्यव्यार्धगृहकृतिं वसानं विश्वाधं विश्वबधं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रम्। ध्याये नित्यं महेशं रजतगिरिनिभिं चारुचन्द्रं वतंसं रत्नाकल्पोज्ज्वलां परशुमृगवराभीतिहस्तं प्रसन्नं पद्मसीनं समं तातं स्तुततं अगर्ण्यव्यार्धगृहकृतिं वसानं विश्वाधं विश्वबधं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रम्। ध्याये नित्यं महेशं रजतगिरिनिभिं चारुचन्द्रं वतंसं रत्नाकल्पोज्ज्वलां परशुमृगवराभीतिहस्तं प्रसन्नं पद्मसीनं समं तातं स्तुततं अगर्ण्यव्यार्धगृहकृतिं वसानं विश्वाधं विश्वबधं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रम्। ध्याये नित्यं महेशं रजतगिरिनिभिं चारुचन्द्रं वतंसं रत्नाकल्पोज्ज्वलां परशुमृगवराभीतिहस्तं प्रसन्नं पद्मसीनं समं तातं स्तुततं अगर्ण्यव्यार्धगृहकृतिं वसानं विश्वाधं विश्वबधं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रम्। ध्याये नित्यं महेशं रजतगिरिनिभिं चारुचन्द्रं वतंसं रत्नाकल्पोज्ज्वलां परशुमृगवराभीतिहस्तं प्रसन्नं पद्मसीनं समं तातं स्तुततं अगर्ण्यव्यार्धगृहकृतिं वसानं विश्वाधं विश्वबधं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रम्। ध्याये नित्यं महेशं रजतगिरिनिभिं चारुचन्द्रं वतंसं रत्नाकल्पोज्ज्वलां परशुमृगवराभीतिहस्तं प्रसन्नं पद्मसीनं समं तातं स्तुततं अगर्ण्यव्यार्धगृहकृतिं वसानं विश्वाधं विश्वबधं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रम्। ध्याये नित्यं महेशं। रजतगिरिनिभिं चारुचन्द्रं वतंसं रत्नाकल्पोज्ज्वलां परशुमृगवराभीतिहस्तं प्रसन्नं पद्मसीनं समं तातं स्तुततं मगर्ण्यव्यार्धगृहकृतिं वसानं विश्वाधं विश्वबधं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रम्। ध्याये नित्यं महेशं रजतगिरिनिभिं चारुचन्द्रं वतंसं रत्नाकल्पोज्ज्वलां परशुमृगवराभीतिहस्तं प्रसन्नं पद्मसीनं समं तातं स्तुततं मगर्ण्यव्यार्धगृहकृतिं वसानं विश्वाधं विश्वबधं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रम्। ध्याये नित्यं महेशं रजतगिरिनिभिं चारुचन्द्रं वतंसं रत्नाकल्पोज्ज्वलां परशुमृगवराभीतिहस्तं प्रसन्नं पद्मसीनं समं तातं स्तुततं मगर्ण्यव्यार्धगृहकृतिं वसानं विश्वाधं विश्वबधं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रम्। ध्याये नित्यं महेशं रजतगिरिनिभिं चारुचन्द्रं वतंसं रत्नाकल्पोज्ज्वलां परशुमृगवराभीतिहस्तं प्रसन्नं पद्मसीनं समं तातं स्तुततं मगर्ण्यव्यार्धगृहकृतिं वसानं विश्वाधं विश्वबधं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रम्। ध्याये नित्यं महेशं रजतगिरिनिभिं चारुचन्द्रं वतंसं रत्नाकल्पोज्ज्वलां परशुमृगवराभीतिहस्तं प्रसन्नं पद्मसीनं समं तातं स्तुततं मगर्ण्यव्यार्धगृहकृतिं वसानं विश्वाधं विश्वबधं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रम्। ध्याये नित्यं महेशं रजतगिरिनिभिं चारुचन्द्रं वतंसं रत्नाकल्पोज्ज्वलां परशुमृगवराभीतिहस्तं प्रसन्नं पद्मसीनं समं तातं स्तुततं मगर्ण्यव्यार्धगृहकृतिं वसानं विश्वाधं विश्वबधं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रम्। ध्याये नित्यं महेशं रजतगिरिनिभिं चारुचन्द्रं वतंसं रत्नाकल्पोज्ज्वलां परशुमृगवराभीतिहस्तं प्रसन्नं पद्मसीनं समं तातं स्तुततं मगर्ण्यव्यार्धगृहकृतिं वसानं विश्वाधं विश्वबधं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रम्। ध्याये नित्यं महेशं रजतगिरिनिभिं चारुचन्द्रं वतंसं रत्नाकल्पोज्ज्वलां परशुमृगवराभीतिहस्तं प्रसन्नं पद्मसीनं समं तातं स्तुततं अगर्ण्यव्यार्धगृहकृतिं वसानं विश्वाधं विश्वबधं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रम्। ध्याये नित्यं महेशं रजतगिरिनिभिं चारुचन्द्रं वतंसं रत्नाकल्पोज्ज्वलां परशुमृगवराभीतिहस्तं प्रसन्नं पद्मसीनं समं तातं स्तुततं अगर्ण्यव्यार्धगृहकृतिं वसानं विश्वाधं विश्वबधं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रम्। ध्याये नित्यं महेशं रजतगिरिनिभिं चारुचन्द्रं वतंसं रत्नाकल्पोज्ज्वलां परशुमृगवराभीतिहस्तं प्रसन्नं पद्मसीनं समं तातं स्तुततं अगर्ण्यव्यार्धगृहकृतिं वसानं विश्वाधं विश्वबधं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रम्। ध्याये नित्यं महेशं रजतगिरिनिभिं चारुचन्द्रं वतंसं रत्नाकल्पोज्ज्वलां परशुमृगवराभीतिहस्तं प्रसन्नं पद्मसीनं समं तातं स्तुततं अगर्ण्यव्यार्धगृहकृतिं वसानं विश्वाधं विश्वबधं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रम्। ध्याये नित्यं महेशं रजतगिरिनिभिं चारुचन्द्रं वतंसं रत्नाकल्पोज्ज्वलां परशुमृगवराभीतिहस्तं प्रसन्नं पद्मसीनं समं तातं स्तुततं अगर्ण्यव्यार्धगृहकृतिं वसानं विश्वाधं विश्वबधं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रम्। ध्याये नित्यं महेशं रजतगिरिनिभिं चारुचन्द्रं वतंसं रत्नाकल्पोज्ज्वलां परशुमृगवराभीतिहस्तं प्रसन्नं पद्मसीनं समं तातं स्तुततं अगर्ण्यव्यार्धगृहकृतिं वसानं विश्वाधं विश्वबधं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रम्। ध्याये नित्यं महेशं रजतगिरिनिभिं चारुचन्द्रं वतंसं रत्नाकल्पोज्ज्वलां परशुमृगवराभीतिहस्तं प्रसन्नं पद्मसीनं समं तातं स्तुततम् अगर्ण्यव्यार्धगृहकृतिं वसानं विश्वाधं विश्वबधं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रम्। ध्याये नित्यं महेशं रजतगिरिनिभिं चारुचन्द्रं वतंसं रत्नाकल्पोज्ज्वलां परशुमृगवराभीतिहस्तं प्रसन्नं पद्मसीनं समं तातं स्तुततम् अगर्ण्यव्यार्धगृहकृतिं वसानं विश्वाधं विश्वबधं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रम्।